कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमाहात्म्यं। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम्। अतः द्वितीयोऽध्यायः भक्ति को दुख को दूर गर्नका लागि नारद को उद्योग। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाभोज्यं निस्मरः दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात् पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका त्वया हूतस्तु भगवान् याति नीचगृहेष्वपि सत्यादित्रियुधे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्म सायुज्यकारिणी इति निश्चत्यचिद्रूपः सद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभाम्। वधूञ्जलिं त्वया पुष्टिं किं करोमीति चैकदा त्वं ततः ज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च अङ्गीकृतं त्वया तद्वै प्रसन्नो बुद्धरिस्तदा मुक्तिं दास्यं ददौ तुभ्यं ज्ञानवैराग्यकाभिमौ पोषणं स्वयं रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तिविपोषाय छायारूपं त्वया कृतं मुक्तिज्ञानं विरक्तिं च सह कृत्वा गता भुवि कृता द्विद्वापरस्यान्तं महन्देन संस्थिता कलौ मुक्तिक्षयं प्राप्ता पाखण्डामयपीडिता त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा स्मृता त्वयापि चात्रैर्व मुक्तिरायाति याति च पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्वैव रक्षितौ उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्चत्वमुपायं चिन्तयाम्यहम् कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिस्त्वां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मास्तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये त्वदन्विताश्च ये जीवा भविष्यन्ति कलाभिः पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम् येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भर्वते न तपोर्भिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्हि साध्यते भक्त्या प्रमाणां तत्र गोपिकाः नृणां जन्म सहस्रेण भक्तौ प्रीतिर्हि जायते कालो भक्ति कलौ भक्तिर्भक्त्या कृष्णः पुरै स्थितः भक्तिद्रोहकराये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविदिन्दकः अलं वरतैरलं तीर्थैरलं योगैरलं मखैः अलं ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा सुत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्यसा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिर्वाच अहो नारदो धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिद्विमुच्चामि चित्ते स्थास्यामि सर्वदा कृपालु न त्वया साधो मद्वाधाध्वंसिता क्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय बोधय सुत उवाच
तस्य वचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यत्मानौ तदा तेन कथं चिच्चोत्थितौ बलात् नेत्रैरनवलोकन्तौ जिभ्रन्तौ सालसाभुकौ बकवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ छुच्छामौ तौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयमयेति च अहो निन्द्रा कथं याति वृद्धित्वं च महत्तरं चिन्तयन्नीति गोविन्दं स्मारयामास भार्गवं व्योमवाणी तदैवाभून्मारीशे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर तते कर्माभिधास्यन्ति साधवः साधुभूषणाः सत्कर्मणि कृते तस्मिन् सनिद्राभ्रेददानयो गमिष्यति क्षणाद् भक्तिः सर्वतः पसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन् नारद उवाच अनया काशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेतयोः को भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभासय सुत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन पोचुर्दुर्गेयमिति च परे मुखीभूतास्तथान्ये तु कियन्तस्तु पलायिता हाहाकारो महानासीस्त्रैलोक्ये विस्मयावह वेदवेदान्तघोषैश्च गीतापाठैर्विबोर्धितं भक्तिज्ञानविरागाणां नोदतिष्ठस्त्रिकं यदा उपायो नापरोऽस्तीति कर्णे कर्णे जपन् जनाः योगिना नारदेनापि सोऽयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानसैः एवं ऋषिगणैः पुष्टैर्निर्नियुक्तं दुरासदं ततश्चिन्तातुरः सोऽथ बदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावद्ददर्श पुरतः सनकादिन्मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिसत्तमः नारद उवाच इदानीं भूरिभागेन भवद्भिः सङ्गमो भवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायनसंयुक्ताः पूर्वेशामपि पूर्वजाः सदा वैकुण्ठनीलया हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कथामात्रैकजीविनाः हरिशरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्ट जरायुष्मान्न बाधते एकां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दया परहि अशरीरगिरोक्तं यत्तिक्तं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखमुपपद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारौचु
मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारदधन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानामग्रणीः योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि कटते कृष्णदासस्य भक्ते संस्थापना सदा ऋषिभिर्बहवो लोके पन्थानः प्रकृतिकृता श्रमसाध्याश्च ते सर्वे प्राय स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थः स तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म त्ववनिर्दिष्टं व्योमवाच तु यत् पुरा तदुच्यते शृणुस्वाध्य स्थिरचित्तः प्रसन्नधीः द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्याययज्ञानयज्ञाश्च ते तु कर्म विसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञः स्मृतो बुधैः श्रीमद्भागवतालापः स तु गीतः सुखादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् भ्रजिष्यति हि द्वयोः कष्टं सुखं भक्तेर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भगवतध्वनेः कलिर्दोषा इमे सर्वे सिंहशब्दाद्वृका इव ज्ञानवैराग्यसंयुक्ता भक्तिप्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडा करिष्यति नारद उवाच वेदवेदान्तघोषैश्च गीतापाठै प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठस्त्रिकं यदा श्रीमद्भागवतालापात् तत्कथं बोधयिष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिदन्तु संशयहेवनं भवन्तो मोघदर्शना विलम्बो नात्र कर्तव्यः शरणागतः वत्सलाः कुमार उचु वेदोपनिषदां सारा जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृते आमूलाग्रं रसस्तिष्ठान्नास्ते न स्वधते यथा स भूयः सम्पृथग्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पिर्न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षुणामपि मध्यातं शर्करा व्यापतिस्तति पृथग्भूता च सा मिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदसुस्नाते गीताय अपि कर्तरि परितापवती व्यासे मुह्यत्यज्ञानसागरे ततः त्वया पुरा प्रोक्तं ततो श्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्वदो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवन् श्रीमद्भगवतं श्रव्यं शोकदुःखविनाशनम् नारद उवाच यदर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवदुःखदवादितानां निःशेषशेषमुखगीतकथैकपानः प्रेम प्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि तदोदयक्ते विवेकः इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः।